ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्रीलक्ष्मीवल्लभारम्भां विघ्नो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो जनः प्रचोदयात् ओमापो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्सुवरं शुभाभ्यां शुभे शोभनेऽभ्युदये मुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वरमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीवेङ्कटाचलस्य श्रीहोबलगरुडाचलस्य पूर्वदिग्भागे श्रीरङ्गास्योत्तरदेशे कृष्णाकावेर्योर्मध्यदेशे भगवदालये भगवद्भागवताचार्यतरणसन्निधौ अस्मिन् वर्तमानेन व्यावहारिकचान्द्रमानेन प्रभवाधिष्ठितंवत्सराणां मध्ये स्वस्ति श्रीविश्वावसुनामसंवत्सरे दक्षिणाजने वर्षऋतौ श्रावणमासे कृष्णपक्षे त्रयोदश्यां वासरः वासरस्तु बृहस्पतिवासरयुक्तायां शुभनक्षत्रशुभयोगशुभकरणे एवं विशेषविशिष्टायां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रीमद्खिलाण्डकोटिब्रह्माण्डनायकस्य श्रीयःपदे एतदो श्रीक्षेत्रवासिनः श्रीभुवनीलासमेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थो श्रीमान् हेटमानस्य आत्रेयसुगोत्रोद्भवस्य झान्सी राणीनाम्न्याः सहकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य वेङ्कटसुशीलादेवीनाम्न्याः सहकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य लक्ष्मीकुमारीनाम्न्याः सहकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य सहकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य श्रीनिवासतरुणराजीवनामधेयस्य धर्मपत्नी श्रीलतानाम्न्याः सहकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य जयशङ्करशर्मानामधेयस्य धर्मपत्नी कमलादेवीनाम्न्याः सहकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य फणिकुमारशर्मानामधेयस्य धर्मपत्नी मधुशालिनीनाम्न्याः सहकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य राजलक्ष्मीनाम्न्याः सहकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य कुमारात्रेयनामधेयस्य धर्मपत्नी सुब्बहिमबिन्दूनाम्न्याः सहकुटुम्बस्य पराशरगोत्रोद्भवस्य कृष्णकिशोरनामधेयस्य धर्मपत्नी रम्यप्रणीतानाम्न्याः सहकुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीकरनामधेयस्य धर्मपत्नी मानसानाम्न्याः सहकुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीरामनामधेयस्य धर्मपत्नी अनुराधानाम्न्याः सहकुटुम्बस्य काश्यपसुगोत्रोद्भवस्य मायालक्ष्मीनाम्न्याः सहकुटुम्बस्य काश्यपसुगोत्रोद्भवस्य शिवप्रसादनामधेयस्य धर्मपत्नी श्रीवल्लीनाम्न्याः सहकुटुम्बस्य अयवालगोत्रोद्भवस्य वेङ्कटरमेशनामधेयस्य धर्मपत्नी श्रीदेवीनाम्न्याः सहकुटुम्बस्य वसिष्ठगोत्रोद्भवस्य शरत्चन्द्रनामधेयस्य धर्मपत्नी निहितानाम्न्याः सहकुटुम्बस्य वल्लट्टगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य धर्मपत्नी सुब्रह्मण्येश्वरीनाम्न्याः सहकुटुम्बस्य कुलकुलगोत्रोद्भवस्य पट्टाभिनामधेयस्य धर्मपत्नी पद्मानाम्न्याः सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य अरुणप्रकाशनामधेयस्य धर्मपत्नी सुनीतानाम्न्याः सहकुटुम्बस्य पुष्पालगोत्रोद्भवस्य आदिशिववरप्रसादनामधेयस्य धर्मपत्नी सत्यवाणीनाम्न्याः सहकुटुम्बस्य नवनन्दलगोत्रोद्भवस्य अञ्जनाप्रियानाम्न्याः सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य ललितम्मानाम्न्याः सहकुटुम्बस्य वसुमरेणगोत्रोद्भवस्य बालकुण्डयनामधेयस्य धर्मपत्नी अञ्जम्मानाम्न्याः सहकुटुम्बस्य बवडिपल्लगोत्रोद्भवस्य निरञ्जनकुमारनामधेयस्य धर्मपत्नी वेङ्कटदुर्गानाम्न्याः सहकुटुम्बस्य उल्लट्टगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी आनन्दवल्लीनाम्न्याः सहकुटुम्बस्य सबान्धवस्य सपरिवारस्य क्षेमस्थैर्यथैर्यविद्यविद्याभयारोग्य ऐश्वर्याभिवृद्ध्यर्थं मेतरौ श्रीकृक्षेत्रवासिनः श्रीभुवनीलासमेत श्री श्रीनिवासस्वामिनः विद्यमानारविन्दे गोक्षेत्रे गोपूजां करिष्ये।